गणेशपुराणम् उपासनाखण्ड 82तमोऽध्यायः। रामेण मयूरेशक्षेत्रे तपः, मयूरेशे दर्शनम्, परशुप्राप्तिश्च। व्यास उवाच कथं रामो बाल एव कृतवीर्यसुतेनः, एकाकी बहुसैन्येन सहस्रभुजशालिना, अजयत्तं महावीरं तन्मे कथय विस्तरात्। क उवाच एकस्मिन् दिवसे रामो मातरं परिपृष्टवान्। राम उवाच यस्मादिन्द्रादयो देवा बिभ्यति त्रासकम्पिताः, अनन्तं यस्य सैन्यं तच्चतुरङ्गसमन्वितम्, कथं विजेष्ये तं मातरुपायं मेऽखिलं वद। एकविंशतिवारं च कथं क्षत्रियां धराम्, करिष्ये वद तत्सर्वं त्वत्प्रसादात् जयो भवेत्। अतुला मम कीर्तिश्च सर्वलोकेषु विश्रुता। मातोवाच विजयस्ते भवेत्पुत्र शङ्कराराधनं कुरु, तुष्टे तस्मिन् महादेवे सर्वं सेत्स्यति वाञ्छितम्। इति तद्वचनं श्रुत्वा रामः कैलासमायया प्रणम्य मातृचरणावाशिषं प्रतिगृह्य च, तत्रापश्यन् महादेवं रत्नसिंहासने स्थितं, बद्धाञ्जलिपुटो रामो नत्वा तुष्टावतं तदा। राम उवाच नमो देवदेवेश गौरीश शम्भो, नमो विश्वकर्त्रे नमो विश्वभर्त्रे, नमो विश्वहर्त्रे नमो विश्वभर्त्रे, नमो विश्वधाम्ने नमश्चन्द्रधाम्ने, नमो निर्गुणाय मलज्ञानहेतोर्निराकार साकार नित्याय तेस्तु। नमो देव वेदार्थशास्त्रादिगाय, नमो व्यक्तव्यक्तात्मने सत्स्वरूप, गुणत्रये प्रबोधाय गुणातीताय ते नमः। नमः प्रपञ्चविदुषे प्रपञ्चरहिताय ते। क उवाच इति स्तोत्रं समाकर्ण्य परितुष्टो महेश्वरः। उवाच राममामन्त्र्य तृप्तो वाक्यामृतेन ते, वरं वृणीष्व मत्तस्त्वं यं यं कामयसे हृदि, जानामि जामदग्न्यं त्वां रेणुकातनयं द्विज। राम उवाच कार्तवीर्येण दुष्टेन कामधेनुमापेक्षत, जमदग्नेरतो रोषात् अपराधं विना प्रभो। रेणुका ताडिता बाणैः समन्ताज्जननी मम, 21 संख्याकैर्भुक्त्वापि सेनया सह, जहितं दुष्टनृपतिम् इति मात्रा नियोजितः,
त्वामहं शरणं यात उपायं वद तत्वधे त्रिसप्तवारं तेनैव कुर्यां निक्षत्रियां महीं क उवाच एवं विदित तत्त्वार्थो महादेवो जगात्तम आलोक्य प्रणिधानेन जयोपायं सुखावहं षडक्षरं महामन्त्रं द्विरदाननतोषकम् कथयामास रामाय जपं कुरु प्रयत्नतः लक्षमात्रं च होमं च दशांशेन समाचर तर्पणं तद्दशांशेन भोजनं ब्राह्मणानां महाभक्त्या प्रसन्नो भवीत भुवि गजाननो देवदेवः सर्वकार्यं करिष्यति इति तद्वचनं श्रुत्वा प्रणम्य भवमादरात् आज्ञां गृहीत्वा रामो सावचलायां भ्रमन् कृष्णाय उत्तरे देशे पश्यत्स्थानमानुत्तमम् नानावृक्षलताजालैरभिरामं सुसिद्धिदम् तत्र करोत् अनुष्ठानं यथोक्तं तेन शम्भुना इन्द्रियाणां च मनसो वृत्तिं स्थाप्य गजानने आवर्तयन् महामन्त्रम् एकाङ्गुष्ठस्थितो द्विजः जुहाव तर्पयामास भोजयामास वै द्विजान् दशांशेन यथाक्रमम् ततः प्रसन्नो भगवान् आविरासीत् गजाननः चतुर्भुजो महाकायो महामायोऽति सुन्दरः नागयज्ञोपवीति च नानालङ्कारशोभितः मुकुटिकुण्डले भ्राजचारो गण्डोलसन्मुखः मुक्ताप्रवालमालाभैर्भ्राजत् वक्षा महाभुजः पाराशुं कमलं दन्तं मोदकांश्च ददद्भुजैः पुष्करे धृत्वा भामयन् स्वेच्छया विभुः प्रभया भासयन् सर्वा दिशो विदिश एव च ददर्श रामोऽकस्मात्तं न्यमीलयत चाक्षिणी तत्तेजसा प्रतिहते तत्तस्तुष्टावतं द्विजः राम उवाच सहस्रादित्यसङ्काश नमस्ते जगदीश्वर नमस्ते सर्वविद्येश सर्वसिद्धिप्रदायक विघ्नानां पतये तुभ्यं विघ्ननिवारण सर्वान्तर्यामिने तुभ्यं नमः सर्वप्रियङ्कर भक्तप्रियाय देवाय नमो ज्ञानस्वरूपिणे नमो विश्वस्य कर्त्रे ते नमस्तत्पालकाय च निवारय महाविघ्नं तपोनाशकरं मम क उवाच इति स्तुतिं समाकर्ण्य सौम्यतेजा गजाननः उवाच रामं सम्भ्रान्तं स्वस्यैव तिग्मतेजसा गणेश उवाच यं ध्यायसि दिवारात्रौ मन्त्रं जप्त्वा षडक्षरम् वरं दातुं समायातः सोऽहं राम तवाधुना वरं वृणीष्व
तस्त्वं यद्यद् वाञ्छसि चेतसा ब्रह्माण्डानामनेकानां सृष्टपातापहारकः नैव जानन्ति मे रूपं ब्रह्माद्या मुनयोऽपि च राजर्षयश्च सर्वेऽपि सोऽहं ते दर्शनं गताः रामोवाच यो प्रमेयो किलाधारः सृष्टिसंहारकारकः यो न वेदैर्न तपसा न यज्ञैर्व्रतसञ्चयैः न दानैर्नैव योगैश्च जनानां दृष्टिगोचरः सोऽहं त्वं ये मया दृष्टोऽनुग्रहात् तव विघ्नप किमन्यत्वरये देव भक्तिं देहि निजां दृढाम् गणेशोवाच भविता मम भक्तिस्ते दृढा राम द्विजोत्तम प्रलोभितस्यापि वरैर्न ते बुद्धिसु विह्वला परशुं मे गृहाणत्वं सर्वशत्रूणि बर्हणं नाम ते परशुरामेति त्रयलोक्ये ख्यातिमेष्यति कवच एवं तस्मै वरं दत्त्वा परशुं च गजाननः पश्यतां सर्वलोकानाम् अन्तर्धानं ययौ तदा रामो स्थापयामास महागणपतिं तदा ब्राह्मणैर्वेदवेदाङ्गशास्त्रविद्भिः समं मुदा ब्राह्मणान् भोजयामास दत्त्वा दानान्यनेकशः प्रासादं कारयामास रत्नस्तम्भयुतं दृढं सम्पूज्य तं परिक्रम्य प्रणिपत्य गजाननम् रामप्रसन्नमनसा प्रययौ निजमन्दिरम् ततो रामो जुहावोच्चैः कार्तवीर्यं धरापतिम् युद्धे तु शातयामास राज्ञ बाहुसहस्रकम् निक्षत्रियां च पृथिवीं चक्रे त्रिसप्तवारतः ब्राह्मणेभ्यो ददौ पृथ्वीं यज्ञं कृत्वा स दक्षिणम् पुपूजुस्तं तदा लोका ज्ञात्वा विष्णुं तमीश्वरम् दृष्ट्वा पराक्रमं तस्य सर्वदेवातिगं दृढम् एवं नानाविधो ब्रह्मन् महिमा ते निरूपितः गजाननस्य देवस्य संक्षेपेण मया सुत निखिलेन न शेषोऽपि क्षमो वक्तुं मुनीश्वर उपासनाखण्डमिदं शृणुयान्मास वो भुवि सर्वान् कामान् अवाप्नोति गणेशं धाम चाप्नुयात् यथेष्टं रमते तत्र यावदाभूत संप्लवम् यथेष्टं रमते तत्र यावदाभूत संप्लवम् इति श्री गणेशपुराण उपासनाखण्डे रामवरदानं नाम 82तमोऽध्यायः।